श्रद्धं प्रार्थयामि यत् अस्मान् उद्बोधयन्तु, अस्मान् स्व आशीर्वचोभिः अभिषिञ्चन्तु इति। डॉक्टर श्रीमन्तः ओंकार नारायण महाभागाः। गंगा पुनाति भालं रेवा कटि प्रदेशम वंदे सदा स्वदेशम एतादृशम स्वदेशम। मम ध्वनि श्रूयते? जी महोदय। ध्वनि सम्यक् आगच्छति? जी। उत्तर प्रदेश संस्कृत संस्थानस्य आयोजितायाम् अस्यां कक्षायां समेषां हार्दं स्वागतम् अभिनन्दनं करोमि। महत् सौभाग्यस्य विषयः यत् अस्मिन् कलियुगे भारत भूमौ देववाणीं पठितुं वयम् अवसरं प्राप्नुमः। विगत कतिचित् वर्षेभ्यः पूर्वं जनानां मनसि एकः भयः उत्पन्नः जातः आसीत्, पुनरपि देववाणी गुञ्जायमाना भविष्यति न वा। किन्तु समये समये महापुरुषाणां भूमौ आगमनं जातं, बहुविध संस्थानाम् अपि निर्माणं जातं। जनाः संस्कृत भाषा या देवभाषा अस्ति जनभाषा भवतु तदर्थं बहुविध प्रयत्नं कृतवन्तः। तस्मिन्नेव उपक्रमे उत्तरप्रदेश संस्कृत संस्थानस्यापि अयं सफलः प्रयासः, येन प्रयासेन न केवलम् उत्तरप्रदेशीयाः अपितु सम्पूर्णदेशस्य अपितु अखिल विश्वस्य जनाः संस्कृतं पठितुं संस्कृतेन संभाषणं कर्तुं समर्थाः भवन्ति। मित्राणि, प्रारम्भे यदा वयं संभाषणं कुर्मः तत्र कदाचित् शुद्धता भवत्येव। अनुभवकथने बहवः छात्राः अनुभवं कथितवन्तः। अनुभवकथने कदाचित् दोषाः अपि भवन्ति। मनसि एकः भयः भवति, अहं संस्कृतेन वदामि, दोषः भवति चेत् जनाः किं चिन्तयिष्यन्ति। मित्राणि, ते किमपि न चिन्तयिष्यन्ति, ते सर्वेपि प्रसन्नाः भविष्यन्ति। शैशवावस्थायां यदा शिशुः सम्भाषणं प्रारम्भं करोति सः अशुद्धमेव सम्भाषणं करोति, किन्तु तस्य अशुद्ध सम्भाषणं श्रुत्वापि माता गदगदा भवति। पुत्रः वदति इत्येव प्रसन्नतायाः विषयः। पुत्रः शुद्धं वदति अशुद्धं वदति अस्मिन् विषये न चिन्तयति कोऽपि। अयं मूकः न भविष्यति, अयं वक्तुं शक्नोति, वक्तुं पारयति। प्रथमवारं यदा सः उच्चारणं करोति अशुद्धता तत्र भवत्येव। तो तत् अशुद्धतां श्रुत्वा माता गदगदा भवति। ये केऽपि शृण्वन्ति तस्य अशुद्धवाक्यं, यथा तस्य नाम सुरेशः अस्ति, सः सुरेशः न वक्तुं शक्नोति, मम नाम तुलेतः इति वदति, किन्तु तस्य नाम तुलेतः इति शब्दं श्रुत्वा एव प्रसन्नता आयाति। जनाः गदगदाः भवन्ति, माता गदगदा भवति। वयमपि संस्कृतक्षेत्रे कतिचन दिनात्मकाः पुत्राः एव। अस्माकं मुखात् संस्कृतं निःसरति तेव श्रुत्वा संस्कृतमाता गदगदा भवति, सरस्वती माता गदगदा भवति। भारते पुनरपि संस्कृतं विराजितं भविष्यति इति आशा वर्धिता भवति। संस्कृतं किमर्थम् इति प्रश्नाः आयान्ति। मित्राणि, संस्कृतं किमर्थम् इति प्रश्नः समाजः करोति चेत् एकं तु अयं प्रश्नः एव न भवेत्। मातुः सेवा किमर्थम् इति प्रश्नः न भवति। मातुः सेवया लाभः कः, हानि का इति प्रश्नः न करणीयः। मातुः सेवा करणीया इत्येव वरम्। मातुः सेवा करणेन लाभः कः, हानि का, वयं व्यापारिणः न स्मः, वयं धर्मपालकाः स्मः। अयम् अस्माकं धर्मः। यः मानवः धर्माचरणं न करोति तस्य मानवस्य जीवनं पुनः मानवजीवनं न भवति। सः मनुष्यरूपेण मृगाश्चरन्ति इत्येव तस्य गति। अतः अस्माभिः संस्कृतं पठनीयं, संस्कृतेन सम्भाषणं करणीयं, तत्र लाभहानि न द्रष्टव्यम्।
यदि लाभहानिमपि पश्यामश्चेत् हानि तु अत्र कापि नास्ति। लाभः एव लाभः दृश्यते, सर्वविधलाभः दृश्यते। भारतीय संस्कृति संस्कृताधारिता अस्ति। भारते भूत्वा वयं भारतीय संस्कृतिं यदा पालयितुम् इच्छामश्चेत् संस्कृतम् अनिवार्यम्। संस्कृत ज्ञानेन विना संस्कृतेः ज्ञानं न भवति, संस्कृतेः ज्ञानेन विना संस्कृति पालनं न भवितुमर्हति। भारते वयं जन्मं प्राप्यापि संस्कृति विहीना भविष्यामः। भारतीय संस्कृति यदि अस्मासु नास्ति चेत् भारतीयः वयं कथम्? तो भारतीयाः भवितुं संस्कृतं पठनीयम्। अस्माभिः मानवः भवितुं संस्कृतं पठनीयम्। मानवीय आचरणं भवतु, मानवीय मूल्यानां रक्षणं भवतु, तदर्थं संस्कृतं पठनीयम्। संस्कृतं केवलं धनोपार्जनस्य एका विधि नास्ति। धनोपार्जनाय तु संस्कृतम् अस्त्येव। या कापि वयं विद्यां पठामः, विद्या धनोपार्जनं भवतु, विद्यार्थकरी भवतु। अन्यासु विद्यासु संस्कृतम् एतादृशी विद्या अस्ति येन इयं विद्या तु धनोपार्जनं कारयति एव। धनोपार्जनम् अर्थकरी तु विद्या अस्ति एव, किन्तु तत्र अस्माकं मानवीय मूल्यानां विकासाय विश्वे न कापि भाषा अस्ति एतादृशी। सर्वत्र स्वार्थपरक जीवनं जीवितुं जनाः प्रयत्नं कुर्वन्ति। विदेशेषु अर्थोपार्जनं कर्तुं तु बहवः जनाः सन्ति, किन्तु तेषां जीवनेन कः लाभः? तेषां जीवनं केवलं स्वार्थपरकं भवति। तत्र कुटुम्बनिर्माणं न कर्तुं शक्नुवन्ति। समाजनिर्माणस्य तु कल्पना एव नास्ति। यः कुटुम्बनिर्माणं न कर्तुं शक्नोति सः समाजनिर्माणमपि न कर्तुं शक्नोति। यः समाजनिर्माणं न कर्तुं शक्नोति सः मानवीय मूल्यानां रक्षणं कथं कर्तुं शक्नोति? मानव जीवनं केवलम् अस्माकं व्यक्तिगतं जीवनम् इति न। भूमौ ये केऽपि जीवाः सन्ति, ये केऽपि प्राणिनः सन्ति, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया इति भावनया यः जीवति स एव तु मानवः। तो यत्र सर्वेषां कल्याणस्य कल्पना क्रियते, तया कल्पनया मानवीय मूल्यानां प्रवर्धनं भवति। तानि मानवीय मूल्यानि संस्कृत पठनात् एव आयान्ति। अन्यथा अस्माकं जीवनं केवलम् उदरपोषणार्थमेव भवति। धनोपार्जनं कृत्वा स्वकीय केवलं वैभवं तु वर्धयामः, किन्तु जीवनं नष्टं कुर्मः। तो जीवनं नष्टं न भवतु, मानवः मानवः भवतु, अस्माकं जीवनं धन्यं भवतु। भूमौ यस्मात् कारणात् वयम् अवतीर्णाः आगताः, तद् कार्यं सफलं कृत्वा एव इतः गमिष्यामः। धर्मपूर्वकं जीवनं जीवितव्यं, संस्कारितं जीवनं जीवितव्यं, मानवीय जीवनं जीवितव्यं। मानवीय जीवनं जीवित्वा पुनः अस्माभिः देवत्वं प्राप्तव्यं। तन्निमित्तं देववाणी जनवाणी भवतु, अस्माकं कंठे विराज्यतां। तदर्थम् अस्माभिः प्रयत्नः सदैव करणीयः। एवमेव भवन्तः संस्कृतेन सम्भाषणं कुर्वन्तु, अन्यैः सह अपि सम्भाषणं कुर्वन्तु। ये संस्कृतेन वक्तुं न जानन्ति तैः सह अपि संस्कृतेन सम्भाषणं कुर्वन्तु, येन ते प्रेरिताः भवेयुः। तेषां कर्णयोः संस्कृतं यदा प्रविशति तेषामपि इच्छा जागृता भवति। ओ, संस्कृतं भारते जनाः वदन्ति, अहमपि वक्तुम् इच्छामि, अहमपि वक्तुं शक्नोमि। तदर्थं सः प्रयत्नं करोति। यदा सः प्रयत्नं करोति, अनेन क्रमेण अस्माकं संस्कृतकुटुम्बस्य वर्धनं भवति। यदा संस्कृतकुटुम्बवर्धनं भवति, तदा वयं वक्तुं शक्नुमः विश्वम् एकनीडम्। यदा विश्वम् एकनीडम् इति परिकल्पना सिद्ध्यति, तदा अस्माकं जीवनं धन्यं भवति। तद्निमित्तं वदतु संस्कृतं, जयतु भारतम्। धन्यवादः आचार्यः। भवताम् आशीर्वादेन वयं सर्वेपि गद्गदाः, वयं सर्वेपि पुनीताः। एवमेव अस्मिन्नेव क्रमे वयम् अग्रे चलामः।
तत्र यथा महोदयेन प्रतिपादितं, महोदयेन यत् अत्र उक्तम्, एषः समाजः लघुसमाजः, तत्र बृहद् नास्ति। यतोहि कुत्रचित् वयं मिलितवन्तः स्यात्, तर्हि पुनः वयं मेलितुं न शक्नुमः इति नास्ति।